ज्येष्ठागत नमः पूर्वजागत परजागत नमो मध्यमागत परस्मागत नमो जघन्यागत मुक्तिजागत नमः शोच्यागत प्रतिसर्त्यागत नमो याम्यागत क्षेम्यागत नमः उर्वर्यागत कल्यागत नमः श्रोत्यागत वधान्यागत नमो वन्यागत कक्ष नमः श्रवागत प्रतिश्रवागत नमः आतुषेनागत आसुरतागत नमः दूरागत पक्षिन्दते च नमो वर्तिने च वरुत्तिने च नमो बिल्बिने च कपतिने च नमः श्रुतागत श्रुतसेनागत दन्दुभ्याय च हनन्याय च नमो दृष्टवे च प्रमृषाय च नमो दूताय च प्रगिताय च नमो धीमते च नमस्ते श्लेषवे च युधिमे च नमः स्वायुधाय च सुतन्मने च नमः स्मृत्याय च नमः कात्याय च दीप्त्याय च नमः सूर्याय च सरस्याय च नमो नाथ्याय च नमः सूर्याय च वत्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च नमः इन्द्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वात्सप्याय च वात्सुपाय च ॐ नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः संगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पथाय च दूरे पथाय च नमो हन्त्रे च हनीगरे च नमो कृष्णे च हरिकेते च नमस्कार नमः भवे च मयो भवे च नमः स्कन्दराय च वदस्कराय च नमः शिवाय च शिवतराय च नमः जाय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय प्रोत्तरणाय च नमः आचार्याय च लास्याय च नमः सस्याय च धेन्याय च नमः शिरस्याय च प्रभास्याय च च प्रपद्याय च नमः केगं शिलाय च शयनाय च नमः कपद्दिने च नमो गोत्याय च नित्याय च नमः कल्प्याय च गेत्याय च नमः कात्याय च नमो हृदयाय च निवेष्ट्याय च नमः पागं सव्याय च रजस्याय च नमः शुत्याय च हरित्याय च नमो गुणप्याय च नमः ऊर्ण्याय च शूर्ण्याय च नमः पर्णाय च वन्नसभ्याय च नमो पवरमानाय च अभिज्ञते च नमः आख्यते च नमो विद्येभ्यो देवानां नमो वृक्षीनकेभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्तेभ्यः तस्पते दरिद्रं नीललोहिता पुरुषाणामेषां पशूनां माभेर्मा लोमो येषां किञ्चनाममते याते रुद्रशिवा तनो शिवा विश्वाहते शची रुद्रस्य भेषजी तया नो मृडशिवसी विभागं रुद्राय तपसे कपर्तिते क्षयते राजा सभरामहे वचम् नः समसर्गवते चतुष्पते विश्वं पृष्ठं भवते अस्मिन्नना मानस्तोके तनदेवान आदिशिवानो गोसुमानो अश्वेषु दीर्षः नानो रुद्रभानिधो वतीर्हविष्मन्तो नमसा विद्यते आरात्ते गोघ्न उत पुरुषज्ञे क्षयते राजपुण्यमस्मेते हस्तु शासनो अभिजतेव प्रोष्यता च न सर्वश्चत्वरः ोहेश्वताङ्गर्तसपयुवानं मृगन्नभेवमुपहत्तवोग्रम् द्रस्तवानो अन्यन्ते अस्मन्निवन्तु सेनाः परिणो रुद्रस्य हेतुर्नक्तु परिच्छेदस्य चतुर्पतिदघायुः मगवत्यस्तनश्वमेधस्तोगायतनयाय मृडया मेघष्टमशिपतमशिवो न शिवना भव
वृक्षाय धन्निधाय कृत्तिं वसान आचरति नाकं विप्रदाजयि विकिरितविलोहित नमस्ते अस्तु भगवः ते सहस्रगं हेतयोन्यमस्मन्निव पन्तुताः सहस्रादिता तथा बाहुवोस्तव हेतदः सामीशानो भगवत्पराचीनामुखाकृति सहस्रादिता ससोजे रुद्रा अधिभूम्या सहस्रयोजने वधन्वानि धन्वसि अस्मिन्नहट्टर्दवेन्तरिक्षे भवाधि नीलग्रीवासि विकण्ठा सर्वादहक्षमासनाः नीलग्रीवासि विकण्ठा त्यगतुं रुद्रा उपस्थिताः वृक्षेदशस्त्रिंशरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विचिताशक्तपर्तिनः अन्येषु विदिध्यन्ति पात्रेषु विपतोचनानि ये पथां पतिरक्षण ऐलकृतायकृतः ये तीर्थानि प्रचरन्ति श्रवन्तो निशङ्किनः ये एतावन्तश्च भूयातुं तत्कतिशो रुद्रापि तत्तिरे साकं सहस्रयोजने नमो रुद्रेभ्यो ये पृथिव्यां ये चरिक्षे गेते पिते रामन्नं भवतो भरतभतः तेभ्यो तथ प्राचीर्दश दक्षिणा तथ प्रतीचीर्दशोतीचीर्दशोद्वा यन्तिष्मायस्तनाब्दैकं भोजं वेदताम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् इव वन्दना मृत्योर्मुक्षीयमामृताति यो रुद्र अग्निर्य अच्युतभोजधीशो रुद्र विश्वापवनादिपेत तस्मै रुद्राय नमो अस्तु सुरक्षितन्नायो विश्वसखेतपेशस्य महेशोपनसाग रुद्रन्नमोऽभिर्देवमधुरं गुरस्यायं मे अस्तु भगवान् अयं मे भगवत्परा अयं मे विश्वभेदेशभोजं शिवाभिमर्शनः सहस्रमयुगं वासा मृत्यो मृत्याय हन्तरि तान्यक्षस्य मादता सर्वानवगजामहे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते सदाशिवाय श्रीरुद्राय विष्णवे मृत्युर्मे पाहि रुद्रोमादिशान्तकः सेनान्येनाप्यादस्वा रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः ओम अपना विष्णु सदोष देवावधंत भांगिरः राजस्तमे प्रसवस्तमे प्रयतिस्तमे प्रसिद्धिस्तमे धीतिस्तमे भृतस्तमे स्वरस्तमे श्लोकस्तमे श्रुतिस्तमे ज्योतिस्तमे शुभस्तमे प्राणस्तमे पानस्तमे ध्यानस्तमे सुस्तमे चित्तस्तमे वाक्तमे मनस्तमे चक्षुस्तमे श्रोत्रन्तमे चक्षस्तमे गणन्तमबोधस्तमे गणस्तमालिस्तमे धनुस्तमे शर्मतमे वर्मतमेन्द्रानितमे स्थानितमे परोकुण्डतमे शरीरानितमे येष्टन्तमादिवक्षन्तमे मन्युस्तमे भावस्तमे मस्तमे मस्तमे देवातमे महिमातमे सत्यन्तमे श्रद्धातमे जगस्तमे धनन्तमे वसस्तमे कुशस्तमे क्रीडातमे मोदस्तमे घातन्तमे योगपञ्चमे सुकृतन्तमे वित्तन्तमे वेचन्तमे भूतन्तमे भविष्यस्तमे सुगन्तमे सन्तमे मयस्तमे प्रियन्तमे नकामस्तमे कामस्तमे सौमनसस्तमे भद्रन्तमे श्रेयस्तमे वत्सस्तमे भगस्तमे द्रविणञ्जमे हन्ताचमे धत्ताचमे क्षेमस्तमे धृतिस्तमे विश्वन्तमे महस्तमे यात्रञ्चमे सूस्तमे प्रसूस्तमे क्षीरञ्चमे हयस्तवरतञ्चमे मृतञ्चमे मयस्तमे जीवातुष्टमे दीर्घायुक्तञ्चमे नमित्रञ्चमे भयञ्चमे सुगञ्चमे शयनञ्चमे धूढाचमे सुदिनञ्चमे
ऊर्च मे सुवृता च मे पयश्च मे रसश्च मे कृतं च मे मधु च मे शक्तिश्च मे सतीश्च मे वृष्टिश्च मे जैत्रं च मौद्धित्यं च मे रयिश्च मे राजश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे अक्षितिश्च मे कूयवाश्च मे नञ्च मे सुश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे मुद्राश्च मे हिरण्यञ्च मे यश्च मे श्रीघञ्च मे त्रपुश्च मे लोहञ्च मे किश्च महापश्च मे वीरदश्च मवोषधयश्च मे कृष्णपक्षञ्च मे कृष्णपक्षञ्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे